आइए आप सभी भक्तजनों का कथा संगम में स्वागत है। आज हम आपके बीच श्री विष्णु सहस्रनाम स्तोत्रम सुनाने जा रहे हैं। इस स्तोत्र को सुनने से सारे पाप मिट जाते हैं, धुल जाते हैं। भगवान का सहस्र हजारों नाम की इसमें चर्चा की गई है श्लोक मंत्र के माध्यम से। तो आइए सुने विष्णु सहस्र नाम स्तोत्र। यस्मा अस्मरन् मात्रेण जन्म संसार बंधना विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे नमः समस्त भूतानां मादिभूताय भूभृते अनेकरूपाय विष्णवे प्रभ विष्णवे। श्री वैशम्पायन उवाच श्रुत्वा धर्मम् अशेषेण पवनानि च सर्वशः युधिष्ठिर शन्तनानावं पुनरेवाभयभाषता। श्रीयुधिष्ठिर उवाच किमेकं देवतं लोके किं वाप्येकं परायणम् अस्तुवन्तं कं कमर शान्तं परनुयुरमानवाशुभम्। को धर्म सर्वधर्मानं भवतः परमो मतः जपनमुच्यते जन्तुर्जन्म संसार बन्धनात्। श्रीविष्णुवाच जगत प्रभु देव देवं ननन्तं पुरुषोत्तमम् अस्तुवन्नानां नाम सहस्रेण पुरुष शतकोटिता तमेव चर्चायन नित्यं भक्त्या पुरुषं वयं ध्यायन अस्तुवन। नमस्तस्य नमस्यमश्च यजमान अस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षम् अस्तुवन नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं हस्तैर्वैरचैर्तरसदा। परमं यो महत्तेजं परमं यो महत्तप परमं यो महद्ब्रह्मा परमं यो परायणं। पवित्राणां पवित्रं यो मड्गलां च मड्गलं देवतं देवतानां च भूतानां यो वयपिता यत् सर्वाणि भूतानि भवन्त्यादिजुगागमे यस्मिंश्च प्रलयं यन्ति पुनरेव युगच्छये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनं ऋषिभिः परिगीतानि। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधार गगनसदृशं मेघवर्णं शुभांगं
लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरणं सर्वलोकैकनाथं यस्य स्मरन् मात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानां मादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे स्तोत्रम्। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृतभूतभूता भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमां गति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः सर्वानुर्भूताधिर्निरिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभु विश्वकर्मा मनुस्त्वष्टा अस्थविष्ठः अस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतिस्त्रिक कुवधाम पवित्रं मङ्गलं परम् ईशानः प्राणादः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धनवी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरण शर्मा विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धिः सिद्धे सर्वादिरच्युतः वृखा कपिर्मेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा दृक्षाकृति रुद्रो बहुशिरा बहु बभ्रुर्विश्वोनिन् शुचिस्रवा अमृतः शाश्वतः अस्तानुर्वरारोहो महातपः स्वर्गः सर्वविधभनुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कवे लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृता चतुरात्मा चतुर्दष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनं भुक्ता सहिष्णुर्जगदाद्विजः अनघो विजयो चेता विश्वयोनि पुनर्वसु उपेन्द्रो वामन प्रांशु मोघः शुचिरुचिजितः अतीन्द्रः संग्रहः सर्गो
धृतात्मा नियमो यमः वेद्यो वेद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्या महाशक्तिर्महाद्युते अनिर्देश्य वपो श्रीमान् मे आत्मा महादृधिक महेश्वासो महीभर्ता श्रीनिवासः शतां गते अनिरुद्धः षोडानन्दो गोविन्दो गोवितांपते मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापति अमृत्यो सर्वदृक्सिंहः संधाता सन्धिमांसीधरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिखो निमिखः अस्त्रगवी वाचस्पतिरुदारधि अग्रनिर्ग्रामणि श्रेमान् न्यायायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवर्तात्मा संवृतः संप्रमर्दनः अहसंव्रतको वह्निरलिनीलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग विश्वभोग विभो सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टा शिष्टकृच्छुषि सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः बृखाहि बृखभो विष्णुर्बृखपर्वादृखोदरः वर्धनो वर्धमानश्च विभक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसु नैकरूपो बहुद्रूपः शिपिष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धः अस्पष्टाक्षरो मन्त्रश्चन्द्रासुरभास्करद्युते अमृतांश भूद्भवो भानु शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृतकान्तः कामः कामप्रदः प्रभु युगादिकृत्युर्गावर्त्यो नेकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदन्तजितः इष्टो विशिष्टः शिष्टेस्तः शिखण्डेन मुखो वृखः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपामनिधिरधिष्ठान् मप्रमतः प्रतिष्ठितः अस्कन्दः अस्कन्दधरो धुर्यो वरदो वायुवाहनः
वासुदेव बृहद्भानु रादिदेवः पुरन्दरः अशोकस्तारनस्तारः सुरः सौरिर्जनेश्वरः अनुकूलः सतावर्तः पदमिं पद्मनिभेक्षणः पद्मभानो रविन्दाक्षः पद्मगर्भः शरीरभृत् महिर्धीर्दोद्धात्मा महाक्षो गरुडध्वजः अतुलः शर्वो भीम समजज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासन उद्भवः क्षोभर्णो देवः श्रीगर्भः परमेश्वरः कर्णं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थान अस्थानदो ध्रुव पररद्धि परमस्पष्ट तुष्ट पुष्ट शुभेच्छन रामो विरामो विरजो मार्गो नेयो नेयो नय वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुंठ पुरुषः प्राणः प्राणदः प्राणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्यापतो वायुर्धोक्षः धोक्षजः ऋतुषु दर्शनः कालः परमेष्ठि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारः अस्तवरस्थानो प्रमाणं बीजमव्ययम् अर्थानर्थो महाकोशो महाभोगो महाधन अनिर्विण्णः स्वभिष्ठो घोरधर्मयूपो महामखः नक्षत्रे मिर्नक्षत्री क्षमः क्षमा समीहनः यज्ञयज्ञो महेज्यश्च करतो शत्रं शतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जितक्रोधो वीरबाहुर्विदारण स्वापान स्ववशोऽप्यव्यापी नेकात्मानेकक्रमकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कुतलक्षण गभस्तिनेमिः सस्त्वस्थः शिवो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृदगुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृदोद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो नृतमः सोमः पुरुजित पुरुषोत्तमः विनयो जयः सत्यसन्धो दासारः सान्त्वतां पति जीवो विनियता साक्षी मुकुन्दो मितविक्रमः अभ्यो निधिर्नन्तात्मा महोदधिशयोऽन्तकः अजो महारः स्वाभाव्यो जीता मित्रप्रमोदन आनन्दो नन्दनो नन्दः
सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदनीपति त्रिपदस्त्रिदस्याध्यक्षो महाशृङ्गः कृतान्कृतः महाबाराहो गोविन्द सुसेन कनकाङ्गी गुह्यो गम्भीरगहनो गुप्तश्चक्रगदाधरः वेदाश्वाङ्गो जितः कृष्णो दृढः सङ्कर्षणोचितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामना भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गति सत्तमः सुधन्वखण्ड परशुर्धारुणो द्रविणप्रदः दिवि सप्रिक सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिशामा सामगः श्यामः निर्वाणं भेषकं विखशक् संन्यास कृच्छमः शन्तो निष्ठा सन्ति परायणं शुभांग शान्ति देहसृष्टा कुमुदा कुवलेशया गोहितो गोपितिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृतात्मा संक्षेप्ता क्षेमा कृच्छिवा श्रीवत्सवक्षा श्रीनिवास श्रीपति श्रीमतांबरः श्रीनिवास श्रीनिधि श्रीविभावन श्रीधर श्रीग्रहसेय श्रीमान लोकत्रयाश्रय स्वच्छ श्वङ्गशतानन्दो नन्दित्याजोरतिर्गणेश्वर विजितात्मा विधेयात्मा सतकीर्तिश्छिन्न संशय उदीर्ण सर्वतक्षुर्निःशस्वस्थ स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशना अचिशिरमानर्चितः कुम्भो विशुद्धात्मा विशोधन अनिरुद्धो प्रतिरद्धः प्रद्युम्नो मितविक्रमः कालनेमि निहावीरः शैरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशी हरे कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म विवर्धनः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्म महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहवि अस्तव्यः अस्तवप्रियः अस्तोत्रम् अस्तुतिः अस्तोतारणप्रियः पूर्णः पूर्येता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसु रेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमनाहवि सद्गति सत्कृते सत्ता सद्भूते सत्परायण शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूता वासु वासुदेवः सर्वासुनिल योन्नल दर्पः दर्पदो दृप्तो दुर्धरो अतपराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्त्य शतमूर्ति शतानन
एकोनैकः श्वकः किं यत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सला सुवर्णो वर्णो हेमांगो वरांगस चंदनांगदी वीरहा विषमशून्यो गितास शिर चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृको द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदागर्जः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्बाहुश्च चतुर्गति चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रम दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकशारंग सुतनस्तुस्तनन तंतुर्वर्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमा उद्भवः सुंदर शुंदो रत्नाभः सुलोचना अर्को वाजशना श्रृंगी जयंता सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीष्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दर कुन्दः पर्जन्य पावनो नीला अमृतासोऽमृतवपु सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिक्षत्रुतापनः न्यग्रोदुदम्बरो स्वस्थः चानुरन्ध्राधनिषूदनः सहस्राचिः सप्तजिह्वा सप्तेधा सप्तवाहना अमूर्तिरनघोचिन्त्यो भयदकृद भयनाशना अनुरबृहत्तकृशः अस्थूलो गृहनभिर्निर्निर्गुणो महान् अधृतः स्वधृतः श्वास्यः प्राङ्गवशो वंशवर्धनः भारभृतकथितो योगी योगीशः सर्वकामदः आश्रमः शर्मणः क्षामः सुपर्णो वायुवाहनः धनुर्धनो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्व सहो नियन्ता नियमो अयमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्हो हर अप्रिया कीर्तिवर्धनः विहाय सगतिर्ज्योति सुरुचिरहुत भुग्विभो रविरविरोचना सूर्या सविता रविलोचना अनन्तोऽहूत भुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विन्नः सदा मर्षि लोगाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्पयः स्वस्ति स्वस्ति कृत स्वस्ति स्वस्ति भुक्त स्वस्ति दक्षिणः आरौद्रः कुण्डली चक्री विक्रमोयुर्जित शासन शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रुः पेशलो दक्षो दक्षिणः क्षमिनाम्बरः विद्युत्तमो भीतभयः पुण्य सर्वन कीर्तन उत्तरायणो दुष्कृति
दुष्कृतो कृतिः पुण्यो दुःस्वप्ननाशन वीरः रक्षण सन्तो जीवन पर्यवस्थितः अनन्तरूपो ननन्तशिर जितमन्युर भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूरभुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्मादिर् भीमो भीम पराक्रमः आधार नीलयो दाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणादः प्रणवः पनः प्रमाणं प्राणनीलय प्राणभृत प्राणजीवन तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगा भूर्भुवः स्वस्तरुस्तारः सविता परपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहन यज्ञभृद यज्ञकृत यज्ञे यज्ञभो यज्ञसाधन यज्ञान्तकृत यज्ञोऽयं मननमन्नाद एव च आत्मयोनि स्वयं जातो वैखानसामगायनः देवकी नन्दनः सृष्टा क्षितीशः पापनाशनः शङ्खभिर्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वपर्णायुधम् ॐ नमो इति सर्वपर्णायुधम् ॐ नमो इति सर्वपर्णायुधम्